पृष्ठे ॐ भूः पुनातु शिरसि ॐ भुवः पुनातु नेत्रयोः ॐ स्वः पुनातु कण्ठे ॐ महः पुनातु हृदये ॐ जनः पुनातु नाभ्याम् ॐ तपः पुनातु पादयोः ॐ सत्यं पुनातु पुनः शिरसि ॐ खं ब्रह्म पुनातु सर्वत्र ॐ भूः ॐ भुवः ॐ स्वाहा ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ हृदं च सत्यं चाभिर्भातपसोऽध्यजायत ततो रात्र्यजायत ततः समुद्रो अर्णवः समुद्रादर्णवादधि संवत्सरो अजायत अहोरात्राणि विदधत विश्वस्य विशतो वशि सूर्याचन्द्रमसौ धाता यथा पूर्वमकल्पयत् दिवं च पृथिवीं चान्तरिक्षमथो स्वाहा ॐ शन्नो देवीरभिषय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः ॐ प्राचीदिवमिरधिपतिरस्तितो रक्षिता दिव्यायिषवः तेभ्यो नमो धिपतिभ्यो नमो रक्षितृभ्यो नमः ईशभ्यो नमः एभ्यो अस्तु योऽस्मान् वेष्टियं वयं निशतं भोजं भेदद्मः दक्षिणादिगिन्द्रोऽधिपतिस्थिरक्षिराचिरक्षिता पितरैषवः तेभ्यो नमो धिपतिभ्यो नमो रक्षितृभ्यो नमः ईशभ्यो नमः एभ्यो अस्तु योऽस्मान् वेष्टियं वयं निष्मतं भोजं भेदद्मः प्रतीची दिग्वरुणोऽधिपतिः पिताको रक्षिता नमिषवः तेभ्यो नमो धिपतिभ्यो नमो रक्षितृभ्यो नमः ईशभ्यो नमः एभ्यो अस्तु योऽस्मान् वेष्टियं वयं निशतं भोजं भेदद्मः उदीची दिक्सोमोऽधिपतिः स्वजो रक्षिता शनिरिषवः तेभ्यो नमो धिपतिभ्यो नमो रक्षितृभ्यो नमः ईशभ्यो नमः एभ्यो अस्तु योऽस्मान् वेष्टियं वयं निष्मतं भोजं भेदद्मः ध्रुवाणि विष्णुरधिपतिः कल्माषग्रीवो रक्षिता विरुधैषवः तेभ्यो नमो धिपतिभ्यो नमो रक्षितृभ्यो नमः ईशभ्यो नमः एभ्यो अस्तु योऽस्मान् वेष्टियं वयं निष्मतं भोजं भेदद्मः पूर्वादिबृहस्पतिरधिपतिः शुक्रो रक्षिता वर्षभिषवः तेभ्यो नमो धिपतिभ्यो नमो रक्षितृभ्यो नमः ईशभ्यो नमः एभ्यो अस्तु योऽस्मान् वेष्टियं वयं निष्मतं भोजं भेदद्मः ॐ उद्वयं तमसः स्वाहा पश्यन्त उत्तरं देवं देवताः सूर्यमगन्मज्योतिरुत्तमम् उदयं जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यं चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा
शरत् पश्येम शरदः शतं जीवेम शरदः शतं शृणुयाम शरदः शतं प्रभवाम शरदः शतं दीनाः स्याम शरदः शतं भूयश्च शरदः शतात् ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् हे ईश्वर दयानिधे भवकृपयानिधोहासनादिकर्मणा धर्मार्थकामोक्षाणां सद्यसिद्धिर्भवे नः ॐ नमः शम्भवाय च मयो